घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। हुं कामय देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेत् देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे ताराधिनाथासे त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्रकार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि सङ्ग्रामे जाडदाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत। घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। हुं कामय देवी बलिहोम
प्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं च हरेत् देवि त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे ताराधिनाथासे त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्रकार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि सङ्ग्रामे जाडे दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत। गुरुरूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। हुं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं च हरेत् देवि त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे ताराधिनाथासे त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्रकार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते।
शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत। गुरुरूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। हुं कामय देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरे देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे ताराधिनाथासे त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्रकार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि सङ्ग्रामे जाडे-दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्।